सांब सदा शिवाय नमः। पकड़ लीजिए। ओम भगवते श्री सांब सदा शिवाय नमः। हरि ओम ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधं मा गायत्री त्रिष्टुप् जगति अनुष्टुप् पंक्त्या सह बृहत्ष्णिहा ककुप् सूचीभिः शम्यन्तु त्वा द्विपदाजाश्चतुःपदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च छन्दाः सूचीभिः शम्यन्तु त्वा ओम द्विपदाजाश्चतुःपदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च छन्दाः सूचीभिः शम्यन्तु त्वा सास्तोमाः सा छन्दस आवृतः सा प्रमाः ऋखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्यधीरा अन्वालेभिरेरथ्यो न रश्मिन्न जज्जाग्रतो दूरमुदैति दैवं ततो सुतसथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ओम श्री गणेशाय नमः। हरि ओम ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप् जगति अनुष्टुप् पंक्त्या सह बृहत्युष्णिहा ककुप् सूचीभिः शम्यन्तु त्वा द्विपदाजाश्चतुःपदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च छन्दाः सूचीभिः शम्यन्तु त्वा सास्तोमाः सा छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्यधीरा अन्वालेभिरेरथ्यो न रश्मिन्न जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्माण्यपसो मनीखिणो ये कृण्वन्ति विदथे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत् परिगृहीतममृते न सर्वं मा जेन यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् ऋचः सामजजो गुंखि जस्मिन् प्रतिष्ठिता रथनाभाविवाराः जस्मिंश्चित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरश्वानिव जन्मनुख्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओम ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपाता सभो विगुं सर्वतः स्मृत्वा ततिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं च भाव्यं। ओम भगवते श्री शाम्ब सदाशिवाय नमः। हरि ओम सहस्रशीरेखा पुरुष